श्री गणेशाय नमः। श्री महागणपति सहस्रनाम स्तोत्रम। व्यास उवाच कथम नाम्नां सहस्रं स्वं गणेश उपदिष्टवान् शिवायै तन्ममाचक्ष्व लोकानुग्रह तत्पर। ब्रह्मोवाच देव एवं पुरारातिः पुरत्रयजयोद्यमे अनर्चानाद गणेशस्य जातो विघ्नाकुलः किल। मनसा सा विनिर्धार्य ततस्तद्विघ्नकारणं महागणपतिं भक्त्या समभ्यर्च्य यथा विधि विघ्नप्रशमनो पायं पृच्छत् पराजितः। संतुष्टः पूजया शम्भोर्महागणपतिः स्वयं सर्वविघ्नैकहरणं सर्वकामफलप्रदं। ततस्तस्मै स्वकं नाम्नां सहस्रमिदमब्रवीत्। अब हाथ में जल लेकर विनियोग छोड़ना है। ओम अस्य श्री महागणपति सहस्रनाम स्तोत्र मंत्रस्य महागणपतिर ऋषिः अनुष्टुप छंदः महागणपतिर्देवता गम बीजम हुम शक्तिः स्वाहा कीलकम चतुर्विध पुरुषार्थ सिद्ध्यर्थे जपादौ विनियोगः। अब न्यास करेंगे। ओम गांग अंगुष्ठाभ्यां नमः हृदयाय नमः। ओम गीं तर्जनीभ्यां नमः शिरसे स्वाहा। ओम गूं मध्यमाभ्यां नमः शिखायै वौषट। ओम गैं अनामिकाभ्यां नमः कवचाय हुं। ओम गौं कनिष्ठिकाभ्यां नमः नेत्रत्रयाय वौषट। ओम गह करतलकरपृष्ठाभ्यां नमः अस्त्राय फट्। ध्यानम् पंचवक्त्रो दशभुजो भालचन्द्रः शशिप्रभः मुण्डमालः सर्पभूषो मुकुटाङ्गदभूषणः अग्न्यर्कशशिनो भाभिस्तिरस्कुर्वन् दशायुधः। मनसोपचार पूज्य। यहाँ पर गणेश भगवान की मानसिक पूजा करनी चाहिए। लम पृथिव्यात्मकं गंधम परिकल्पयामि। हम आकाशात्मकं पुष्पं परिकल्पयामि। ओम यम वायवात्मकं धूपं परिकल्पयामि। ओम रम वह्न्यात्मकं दीपं दर्शयामि। ओम वम अमृतात्मकं नैवेद्यं निवेदयामि। ओम शं सर्वात्मकं सर्वोपचारान् समर्पयामि। श्री महागणपतिर्उवाच ओम गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदंष्ट्रो वक्रतुंडो गजवक्त्रो महोदरः लंबोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोद आमोदः सुरानंदो मदोत्कटः हेरम्बः शंबरः शंभुर्लंबकर्णो महाबलः नंदनो अलंपटो अभीरुर्मेघनादो गणंजयः विनायको विरूपाक्षो धीरशूरो वरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो अघनाशनः
कुमार गुरुरीशान पुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अविघ्नस्तुम्बुरुः सिंह वाहनो मोहिनी प्रियः कटंकटो राजपुत्रः शालक सम्मितोमितः कूष्माण्डसाम सम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्घृणिः कविः कवीनां ऋषभो ब्रह्मणां ब्रह्मणस्पतिः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धुसलिलः पूषदन्तभित् उमाङ्केलिकुतकी मुक्तिदः कुलपालनः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यहत दैत्यश्रीः पादाहतिजितक्षितिः सद्यो जातस्वर्ण मुञ्जमेखली दुर्निमित्तहृत् दुःस्वप्नहृत् प्रसहनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खण्डरदः खण्डेन्दुकृतशेखरः चित्राङ्कश्यामदशनो भालचन्द्रश्चतुर्भुजः योगादिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गजपतिध्वजी देवदेवः स्मर प्राणदीपको वायुकीलकः विपश्चिद्वरदो नादोन्नादभिन्नबलाहकः वराहर्दनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपः शम्भुहास्यभूः शम्भुतेजाः शिवाशोकहारी गौरीसुखावहः उमाङ्गमलजो गौरी तेजो भूः स्वरधुनी भवः यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्श्रुतिः ब्रह्माण्डकुम्भश्चिद्व्योम भालः सत्यशिरोरुहः जगज्जन्मलयोन्मेष निमेषो अग्न्यर्कशोमदृक् गिरीन्द्रैकरदो धर्माधर्मोष्ठः शामव्रीहितः ग्रहरक्षदशनो वाणीजिह्वो वाशवनाशिकः कुलाचलांशः सोमार्क घंटो रुद्रः शिरोधरः नदीनदभुजः सर्पाङ्गुलीकस्तारकानखः भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामदोत्कटः व्योमनाभि श्रीहृदयो मेरुपृष्ठो अर्णवोदरः कुक्षिस्थयक्षगन्धर्व रक्षः किन्नरमानुषः पृथिवीकटिः सृष्टिलिङ्गः शैलो रुद्रस्त्रजानुकः पातालजङ्घो मुनिपात्कालाङ्गुष्ठस्त्रयीतनुः ज्योतिर्मण्डललाङ्गूलो हृदयालाननिश्चलः हृत्पद्मकर्णिकाशाली वियत्केलिसरोवरः रुद्रभक्तध्याननिगडः पूजावारी निवारितः प्रतापी कश्यपसुतो गणपो विष्टपी बली यशस्वी धार्मिकः सोजाः प्रथमः प्रथमेश्वरः चिन्तामणिर्द्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो
रत्नसिंहासनाश्रयः तीव्राशिरो धृतपदो ज्वालिनी मौलिलालितः नन्दानन्दितपीठश्री भोगदाभूषिताशनः सकामदायिनी पीठः स्फुरदुग्रासनाश्रयः तेजोवती शिरोरत्नं सत्या नित्यावतंसितः सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजाश्रयः लिपिपद्मासनाधारो वह्निधामत्रयाश्रयः उन्नतप्रबदो गूढगुल्फा संवृतपार्ष्णिकः पीनजङ्घः श्लिष्टजानुः स्थूलोरुः प्रोन्मत्कटिः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः भग्नवामदरस्तुङ्ग शव्यदन्तो महाहनुः ह्रस्वनेत्रत्रयः शूर्प कर्णो निबिडमस्तकः स्तबकाकारकुम्भाग्रो रत्नमौलिनिरङ्कुशः सर्पहारकटिसूत्र सर्पयज्ञोपवीतवान् सर्पकोटिरकटका सर्पग्रैवीयकाङ्गदः सर्पकक्षोदराबन्धः सर्पराजोत्तरीयकः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्तेक्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः श्वेतः श्वेताम्बरधरः श्वेतमाल्यविभूषणः श्वेतात् पत्ररुचिरः श्वेतश्चामरवीजितः सर्वावयसम्पूर्ण सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्य सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्य सर्वकारणकारणं सर्वदैककरासार्गी बीजापुरी गदाधरः इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पाशीधृतोत्पलाशाली मञ्जरीभृत्स्वदन्तभृत् कल्पवल्लीधरो विश्वा भयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान्मुद्गरायुधः पूर्णपात्रीकम्बुधरो बिधृतालिसमुद्गकः मातुलिङ्गधरश्च्यूत कलिकाभृत्कुठारवान् पुष्करस्थस्वर्णघटी पूर्णारत्नाभिवर्षकः भारती सुन्दरी नाथो विनायकरतिप्रियः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः रमा रमेश पूर्वाङ्गो दक्षिणो महेश्वरः महीवराह वामाङ्गो रतिकन्दर्पपश्चिमः आमोदमोदजननः सप्रमोदप्रमोदनः समेधितसमृद्धिश्रीर्रिद्धिसिद्धिप्रवर्तकः दत्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः मदनावत्याश्रिताङ्घ्रिः कृतदौर्मुख्यदुर्मुखः विघ्नसम्प्लवोपघ्नः सेवो निद्रमदद्रवः विघ्नकृन्निघ्नचरणो द्राविणी शक्तिसत्कृतः तीव्रा प्रसन्ननयनो ज्वालिनी पालितैकदृक् मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः कामिनी कान्तवक्त्रश्रीरधिष्ठितवसुन्धरः वसुन्धरा मदोनद्ध महाशङ्खनिधिप्रभुः नमवद् सुमतिमौलि महापद्मनिधिप्रभुः सर्वसद्गुरुसंसेव्यासोचिस्केशहृदाश्रयः ईशानमूर्धा देवेन्द्र
शिखा पवननन्दनः अग्र प्रत्यग्रनयनो दिव्यास्त्राणां प्रयोगवित् ऐरावतादि सर्वा सावारणा वर्णप्रियः वज्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः जया जय परिवारो विजया विजयावहः अजितार्चितपादाब्जो नित्या नित्यावतंसितः विलासिनी कृतोल्लासः शौण्डी सौन्दर्यमण्डितः अनन्तानन्तसुखदः सुमङ्गलः इच्छाशक्ति ज्ञानशक्ति क्रियाशक्तिनिसेवितः सुभगा संसृतपदो ललिता ललिताश्रयः कामिनी कामनः काममालिनी केलिलालितः सरस्वत्याश्रयो गौरीनन्दनः श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः रौद्री मुद्रित पादाब्जो हुम्बीजस्तुङ्गशक्तिकः विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः अमृताब्धिकृतावासो मदघूर्णितलोचनः उच्छिष्टगणेशो गणनायकः सार्वकालिक संसिद्धिर्नित्यशैवो दिगंबरः अनपायो अनंत दृष्टिरप्रमेयो अजरामरः अनाबिलो अप्रतिरथो ह्यच्युतो अमृतमक्षरम् अप्रतर्क्यो अक्षयो अजयो अनाधारो अनामयो मलः अमोघसिद्धिरद्वैतमघोरो अप्रमिताननः अनाकारोऽब्धिभूम्यग्निबलघ्नो अव्यक्तलक्षणः आधारपीठ आधाराधेयवर्जितः आखुकेतन आशापूरक आखुमहारथः इक्षुसागर मध्यस्थ इक्षुभक्षणलालसः इक्षुचापातिरेकश्रीर्ऋक्षुचापनिषेवितः इन्द्रगोपसमान श्रीरिन्द्रनीलसमद्युतिः इन्दीवरदलश्याम इंदुमण्डलनिर्मलः इधमप्रिया इडाभाग इराधामेन्दिराप्रियः इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः ईशानमौलिरीशान ईशानसुत इतिः ईषणात्रयकल्पान्त इहा मात्र विवर्जितः उपेन्द्र उडुभृन्मौलिरुण्डेरक बलिप्रियः उन्नतानन उत्तुंग उदार त्रिदशाग्रणीः ऊर्जस्वानुष्मलमद उहापोह दुराशदः ऋग्यजु सामशम्भूतिर्रिद्धिसिद्धिप्रदायकः ऋजुचित्तैकसुलभ ऋणत्रयविमोचकः लुप्तविघ्नस्वभक्तानां लुप्तशक्तिः सुरद्विषां लुप्तश्रीर्विमुखार्चानां लूताविस्फोटनाशनः एकारपीठ मध्यस्थ एकपादकृतासनः एजिताखिल दैत्य श्रीरेधिताखिल संश्रयः ऐश्वर्यनिधिरैश्वर्य मैहिकामुष्मिकप्रदः ऐरमत्समोन्मेष ऐरावत निभाननः
ओंकार वाच्य ओंकार ओजस्वानोखधिपतिः औदार्य निधिरौधात्य धुर्य औननत्य निःश्वनः अंकुशः शूरनागानाम् अंकुशः शूरद्विषाम् समस्त विसर्गान्त पदेषु परिकीर्तितः कमण्डलुधरः कल्पः कपर्दी कलभाननः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कदम्बगोलकाकारः कूष्माण्डगणनायकः कारुण्यदेहः कपिलः कथकः कटिसूत्रभृत् खर्वः खड्गप्रियः खड्गखान्तान्तस्थः खनिर्मलः खल्वाटशृङ्गनिलयः खट्वाङ्गी खदुराशदः गुणाढ्यो गहनो गस्थो गद्यपद्यसुधार्णवः गद्यगानप्रियो गर्जो गीतगीर्वाणपूर्वजः गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः गुहाशयो गुहाब्धिस्थो गुरुगम्यो गुरोर्गुरुः घण्टाघरघरिका माली घटकुम्भो घटोदरः चण्डश्चण्डेश्वरः सुहश्चण्डीशश्चण्डविक्रमः चराचरपतिश्चिन्तामणिचरवणलालसः छन्दश्छन्दो वपुश्छन्दो दुर्लक्ष्यश्छन्दविग्रहः जगद्यो निर्जगत्साक्षी जगदीशो जगन्मयः जपो जपपरो जप्यो जिह्वा सिंहासनप्रभुः झलज्झलोलसद्दान झङ्कारी भ्रमराकुलः टङ्कारस्फार्षणामष्टङ्कारिमणिनूपुरः ठद्वयी पल्लवान्तस्थ सर्वमन्त्रैकसिद्धिदः डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः ढक्कानिनादमुदितो ढौको ढुण्डिविनायकः तत्त्वानां परमं तत्त्वं तत्त्वं पदनिरूपितः तारकान्तरसंस्थानस्तारकस्तारकान्तकः स्थाणुः स्थाणुप्रियः स्थाता स्थावरं जङ्गमं जगत् दक्षयज्ञप्रमथनो दाता दानवमोहनः दयावान् दिव्यविभवो दण्डभृद्दण्डनायकः दन्तप्रभिन्नाभ्रमालो दैत्यवारणदारणः दष्ट्रालगनद्विपघटो देवार्थनृगजाकृतिः धनधान्यपतिर्धन्यो धनदो धरणीधरः ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः परं व्योम परं धाम परमात्मा परं पदं परात्परः पशुपतिः पशुपाशविमोचकः पूर्णानन्दः परानन्दः पुराणपुरुषोत्तमः पद्मप्रसन्ननयनः प्रणताज्ञानमोचनः प्रमाणप्रत्ययातीतः प्रणतार्तिनिवारणः फलहस्ता फणिपतिः फेत्कारः फाणितप्रियः बाणार्चिताङ्घ्रियुगलो बालकेलिकुतूहली ब्रह्मब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः
ब्रह्मनादाग्र्यचीत्कारो ब्रह्माण्डबलिमेखलः भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः मंत्रो मंत्रपतिर्मंत्री मदमत्तमनोरमः मेखलावान् मन्दगतिर्मतिमत्कमलेक्षणः महाबलो महावीर्यो महाप्राणो महामना यज्ञो यज्ञपतिर्यज्ञ गोप्ता यज्ञफलप्रदः यशस्करो योगगम्यो याज्ञिको याजक प्रियः रसो रसप्रियो रस्यो रंजको रावणार्चितः रक्षो रक्षाकरो रत्नगर्भो राजसुखप्रदः लक्ष्यं लक्ष्यप्रदो लक्ष्यो लक्षस्थो लड्डुकप्रियः लानप्रियो लास्यपरो लाभकृल्लोकविश्रुतः वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः वामदेवो विश्वनेता वज्रनिवारणः विश्वबन्धन विस्कम्भाधारो विश्वेश्वर प्रभु शब्द ब्रह्म समप्राप्य शंभु शक्ति गणेश्वरः शास्ता शिखाग्रनिलयः शरण्यः शिखरीश्वरः षड ऋतु कुसुमस्रग्वी षडाधार षडक्षरः संसार वैद्यः सर्वज्ञः सर्वभेखज भेखजम् सृष्टि स्थिति लय क्रीडा सुरकुंजर भेदनः सिंदूरित महाकुंभ सदसद्व्यक्तिदायकः साक्षी समुद्रमथन स्वसंवेद्य स्वदक्षिणः स्वतंत्रतः सत्यसंकल्पः सामगानरतः सुखी हंसो हस्ति पिशाचीसो हवनम हव्यकव्यभुक् हव्यो हुतप्रियो हर्षो हृल्लेखा मंत्रमध्यगः क्षेत्राधिप क्षमा भर्ता क्षमा परपरायणं क्षिप्रक्षेम करक्षेम नंदाक्षोणी सुरद्रुमः धर्मप्रदो अर्थदः कामदाता सौभाग्यवर्धनः विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः आभिरूप्यकरो वीरश्रीप्रदो विजयप्रदः सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः मेघादा कीर्तिदा शोकहारी दौर्भाग्यनाशनः प्रतिवादिमुखस्तंभो रुष्टचित्तप्रसादनः पराभिचार शमनो दुःखभञ्जनकारकः लवस्त्रुटिः कलाकाष्ठानिमेषस्तत्परः क्षणः घटी मुहूर्तं प्रहरो दिवा नक्तमहर्निशं पक्षो मासो अयनं वर्षं युगं कल्पो महालयः राशिस्तारा तिथिर्योगो वारः करणमंशकं लग्नं होराकालचक्रं मेरुः सप्तर्षयो ध्रुवः राहुर्मन्दः कविर्जीवो बुधो भौमः शशिरविः कालः सृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं च यत् भूरापो अग्निर्मरुद्व्योमाहंकृतिः प्रकृतिः पुमान् ब्रह्मा विष्णु शिवो रुद्र ईशा शक्ति सदाशिवः त्रिदशाः पितरः सिद्धा यक्षा रक्षांसि किन्नराः साध्या विद्याधरा भूता मनुष्याः पशवः खगाः समुद्राः सरिता शैला भूतं भव्यं भवोद्भवः सांख्यं पातञ्जलं योगा पुराणानि श्रुतिः स्मृतिः वेदांगानि सदाचारो मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकं वैखानसं भागवतं सात्वतं पाञ्चरात्रकं शैवं पाशुपतं कालामुखं भैरवशासनं शाक्तं वैनायकं शौरं जैनमाहतसंहिता सदसद्व्यक्तमव्यक्तं सचेतनमचेतनं बन्धो मोक्षा सुखं भोगो अयोगा सत्यमणुर्महान् स्वस्ति हुं फट् स्वधा स्वाहा स्रौषड् वौषड् वशं नमः
ज्ञानं विज्ञानमानन्दो बोधः संविच्छमो यमः एक एकाक्षराधार एकाक्षरपरायणः एकाग्रधीरे कबीर एकानेक स्वरूप धृक् द्विरूपो द्विभुजो द्वयक्षो द्विवर्दो द्विपरक्षकः द्वयमातुरो द्विवदनो द्वन्द्वातीतो द्वयातिगः त्रिधामा त्रिकरस्त्रेता त्रिवर्गफलदायकः त्रिगुणात्मा त्रिलोकादेश त्रिशक्तिशस्त्रिलोचनः चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्मुखः चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः चतुर्विधवचो वृत्ति परिवृत्ति प्रवर्तकः चतुर्थी पूजन प्रीति चतुर्थी तिथि संभवः पंचाक्षरात्मा पंचात्मा पंचास्य पंचकृत्यकृत् पंचाधारः पंचवर्णः पंचाक्षरपरायणः पंचतालः पंचकरः पंचप्रणवभावितः पंचब्रह्ममयस्फूर्तिः पंचावर्णवारितः पंचभक्षप्रियः पंचबाणः पंचशिवात्मकः षट्कोणपीठः षट्चक्रधामा षड्ग्रन्थिभेदकः षडध्वान्तविध्वंसी षडङ्गुलमहाहृदः षड्मुखः षड्मुखभ्राता षट्शक्तिपरिवारितः षड्वैरिवर्गविध्वंसी षड्दूर्भ्यभञ्जनः षट्तर्कदूरः षड्कर्मनिरतः षड्रसाश्रयः सप्तपातालचरणः सप्तद्वीपोरुमण्डलः सप्तस्वर्लोकमुकुटः सप्तशक्तिवरप्रदः सप्ताङ्गराजसुखदः सप्तर्षिगणमण्डितः सप्तछन्दोनिधिः सप्तहोता सप्तस्वराश्रयः सप्ताधिकेलिकासारः सप्तमातृनिषेवितः सप्तछन्दो मोदमदः सप्तछन्दो मखप्रभुः अष्टमूर्तिध्येयमूर्तिरष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभूरष्टपत्राम्बुजासनः अष्टशक्तिसमृद्धिश्रीरष्टैश्वर्यप्रदायकः अष्टपीठोपपीठः श्रीरष्टमातृसमावृतः अष्टभैरवसेव्यो अष्टपशुबन्ध्यो अष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविप्रियः नवनागासनाध्यासी नवनिध्यनुशासितः नवद्वारपुराधारो नवधारनिकेतनः नवनारायणस्तुत्यो नवदुर्गानिसेवितः नवनाथ महानाथो नवनागविभूषणः नवरत्नविचित्राङ्गो नवशक्तिशिरोद्धृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशासाव्यापि विग्रहः एकादशादिभिरुद्रैः स्तुत एकादशाक्षरः द्वादशो दण्डदुर्दण्डो द्वादशान्तनिकेतनः त्रयोदशभिदा भिन्न विश्वे देवाधिदैवतम् चतुर्दशेन्द्रवर्धश्चतुर्दशमनुप्रभुः चतुर्दशादिविद्याढ्य चतुर्दशजगत्प्रभुः श्याम पंचदश पंचदशी शीतांशु निर्मलः षोडशाधारनिलयः षोडशस्वरमातृकः षोडशान्तपदावासः षोडशेन्दुकलात्मकः कला सप्तदशी सप्तदश सप्तदशाक्षरः अष्टादशद्वीपपतिरष्टादशपुराणकृत् अष्टादशौषधीसृष्टिरष्टादशविधिस्मृतः अष्टादशलिपिव्यष्टि समष्टिज्ञानकोविदः एकविंशः पुमानेकविंशत्यङ्गुलिपल्लवः चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपुरुषः सप्तविंशतितारेशः सप्तविंशतियोगकृत् द्वात्रिंशद्भैरवाधीशचतुर्त्रिंशन्महाहृदः षट्त्रिंशत्तत्त्वसम्भूतिरष्टात्रिंशत्कलातनुः नवदेकोनपञ्चाशन् मरुद्वर्निर्गलः पञ्चाशदक्षरश्रेणी पञ्चाशदुद्रविग्रहः पञ्चाशद्विष्णुशक्तिश पञ्चाशन्मातृकालयः द्विपञ्चाशद्वपुः श्रेणी त्रिषष्ट्यक्षरसंश्रयः चतुःषष्ट्यर्णनिर्णेता चतुःषष्टिकलानिधिः चतुःषष्टिमहासिद्ध योगिनी वृन्दवन्दितः अष्टषष्टिमहातीर्थक्षेत्रभैरवभावनः चतुर्नवतिमन्त्रात्मा षण्वत्यधिकप्रभुः शतानन्दा शतधृतिः शतपत्रायते क्षणः शतानीका शतमखः शतधारा वरायुधः
सहस्रपत्रनिलयः सहस्रफणभूषणः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् सहस्रनाम संस्तुत्या सहस्राक्ष बलापहः 10 सहस्रफणभृत् फणिराज कृतासनः 88 सहस्राद्य महर्षि स्तोत्र यंत्रितः लक्षाधीश प्रियाधारो लक्षाधार मनोमयः चतुर्लक्ष जप प्रीतिश्चतुर्लक्ष प्रकाशितः 84 लक्षाणां जीवानां देह संस्थितः कोटि सूर्य प्रतीकाश कोटि चंद्रांशु निर्मलः शिवा भवाब्धुष्ट कोटि विनायक धुरंधरः सप्तकोटि महामंत्र मंत्रिता वयद्युतिः त्रयस्त्रिंशत् कोटि सुरश्रेणी प्रणत पादुका अनंत नामानंत श्रीरंतानंत सौख्यदः अनंत नामानंत श्रीरनंतानंत सौख्यदः इति वैनायकं नाम्नां सहस्रमिदमीरितं श्री महागणपति सहस्रनाम संपूर्णम्।